गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ चतुर्थोऽध्यायः। श्रीशुक उवाच अतः तम् उत्पत्त्यैव अभिव्यज्यमान भगवन्लक्षणं साम्योपशमवैराग्य ऐश्वर्यमहाविभूतिभिः अनुदिनं येधमानानुभावं प्रकृतयः प्रजा ब्राह्मणा देवदाश्च अवनितल समवनाय अतितरां जगृदुः। तस्य वायित्तं वर्ष्मणा वरीयसा बृहश्लोकेन चौजसा बलेन श्रिया यशसा वीर्यशौर्याभ्यां च पिता ऋषभ इतीदं नाम चकार। तस्य इन्द्रः स्पर्धमानो भगवान् वर्षेण ववर्ष तदवधार्य भगवान् ऋषभदेवो योगेश्वरः प्रहस्य आत्मयोगमायया स्ववर्षम् अजनाभं नामाभ्यवर्षते। नाभिस्तु यथाभिलषितं सुप्रजस्त्वम् अवरुध्य अतिप्रमोदभरविह्वलो गद्गदाक्षरया गिरा स्वैरं गृहीत नरलोकसधर्मं भगवन्तं पुराणपुरुषं मायाविलसितमतिः वत्स तातेति सानुरागम् उपलालयन् परां निर्वृतिम् उपगतः। विदितानुरागम् आपौरप्रकृति जनपदो राजा नाभिः आत्मजं समयसेतु रक्षायाम् अभिषिच्य ब्राह्मणेषूपनिधाय सह मेरुदेव्या विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवम् उपासीनः कालेन तन्महिमानमवाप। यस्य पाण्डवेय श्लोका उदाहरन्ति को नु तत्कर्म राजर्षेः नाभेरन्वाचरेत् पुमान् अपद्यतामघात्यस्य हरिः शुद्धेन कर्मणा। ब्रह्मण्योऽन्यः कुतो नाभेः विप्रा मङ्गलपूजिताः यस्य बर्हिषि यज्ञेशं दर्शयामासुः ओजसा। अतः भगवान् ऋषभदेवः स्ववर्षं कर्मक्षेत्रम् अनुमन्यमानः प्रदर्शित गुरुकुलवासो लब्धवरैर्गुरुभिः अनुज्ञातो गृहं येदिनां धर्मान् अनुशिक्षमाणो जयन्त्याम् इन्द्रदत्तायाम् उभयलक्षणं कर्म समां नायां नातम् अभियुञ्जन् आत्मजानाम् आत्मसमानानां शतं जनयामास। येषां खलु महायोगी भरतो ज्येष्ठः श्रेष्ठगुण आसीद् येनेदं वर्षं भारतम् इति व्यपदिशन्ति। तमनुकुशावर्त इलावर्तो ब्रह्मावर्तो मलयः केतुर्भद्रसेन इन्द्रस्पृग्विदर्भः कीकट इति नवनवतिप्रधानाः। कविर्हरिरन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोत द्रुमिलः चमसः करभाजनः इति भागवत धर्मदर्शना नवमहाभागवताः। तेषां सुचरितं भगवन्महिमोपबृंहितं वसुदेव नारद संवादम् उपशमायनं
उपरिष्टाद्वर्णयिष्यामः यवीयां स एकाशीतिर्जायन्ते याः पितुरादेशकरा महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मविशुद्धा ब्राह्मणा बभूवुः भगवान् ऋषभसंज्ञः आत्मतन्त्रः स्वयं नित्यनिवृत्तानर्थपरम्परः केवलानन्दानुभव ईश्वर एव विपरीतवत् कर्माण्यारभमानः कालेनानुगतं धर्ममाचरणेनोपशिक्षयन् अथ द्विधां समवुपशान्तो मैत्रः कारुणिको धर्मार्थयशः प्रजानन्द मृतावरोधेन गृहेषु लोकं नियमयत् यद्यच्चेषण्याचरितं तत्तदनुवर्तते लोकः यद्यपि स्वविदितं सकलधर्मं ब्राह्मं गुह्यं ब्राह्मणैः दर्शितमार्गेण सामादिभिरुपायैर्जनतामनुशशास द्रव्यदेशकालवयः श्रद्धऋद्विग्विविधोद्देशोपचितैः सर्वैरपि क्रतुभिर्यतोपदेशं शतकृत्व इयाज भगवद्ऋषभेन परिरक्ष्यमान एतस्मिन् वर्षे न कश्चन पुरुषो वाञ्छध्याविद्यमानम् इव आत्मनो अन्यस्मात् कथञ्चन किमपि कर्हिचिदवेक्षते भर्तर्यनुसवनं विजृम्भितस्नेहातिशयमन्तरेण स कदाचिद्धटमानो भगवान् ऋषभो ब्रह्मावर्तगतो ब्रह्मर्षि प्रवरसभायां प्रजानां निशामयन्तीनाम् आत्मजानवहितात्मनः प्रश्रय प्रणयभर सुयन्त्रितान्नापि उपशिक्षयन्निति होवाच। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे चतुर्थोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।